जय सिया राम। आइए आज की कक्षा को प्रारंभ करते हैं। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेद पुरुषाय नमः। ओम गम गुरुभ्यो नमः। कल हमने 17 श्लोकों का अध्ययन किया। आज आगामी अध्ययन करते हैं। आइए। श्री सीताराम। जय जानकीनाथ। आइए। वीयदीकार संयुक्तम वीतिहोत्र समन्वितम अर्धेन्दुरसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्द मया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यो वामस्रोतबिन्दु संयुक्तष्टा तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेर्णवार्णकोर्णः स्यात् महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम् पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकाम् त्रिनेत्रां रक्तवसनां भक्ता भक्तकामदुगां भजे। नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीम् यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्षा यस्या जननं लोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्षा जैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवी दुराचारविघातिनी नमामि भयभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षं योधीते स पञ्चाथर्वशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योऽर्चां स्थापयति शतलक्षं प्रजत्वापि सोचारसिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुनश्चर्याविधिः स्मृतः तस्वारं पठेत् यस्तु सद्यः पापै प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तूर्यसन्ध्यायां जपत्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जपत्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जपत्वा प्राणानां प्रतिष्ठा भवति भौमा शिवन्यां
भौमास्विन्यां महादेवी सन्निधं जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषत्। जय सिया राम, जय जानकीनाथ। आज का अध्ययन इतना ही, और आगामी कक्षा में आगामी अध्ययन। जय श्री राम।